व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्न स्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतवृषदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समे विद्वांसाः समेऽपि सहृदयाः छात्राः जिज्ञासवः सहृदयाश्च सज्जनाः संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। गोस्त्रियोरुपसर्जनस्य इति सूत्रस्य व्याख्यानं साम्प्रतं प्रचलति। पूर्वं भगवान् भाष्यकारः तत्र विचारावसरे उक्तवान् यत् पूर्वपदस्य च प्रतिषेधो गोसमासनिवृत्त्यर्थम् इति वार्तिकाराः तस्य व्याख्यानं च भगवता भाष्यकारेण गृहीतम्। तत्र गोनिवृत्त्यर्थं तावन्नार्थः इति रीत्या तत्र पूर्वपदस्य प्रतिषेधः तत्र गोनिवृत्त्यर्थं नास्ति इति साधितवान्। एवमेव साम्प्रतं प्रतिपादयति निवृत्त्यर्थेन चापि नार्थः, अर्थात् समासनिवृत्त्यर्थमपि पूर्वपदस्य च प्रतिषेधः इति यत् कथनं वर्तते तदपि न, अर्थात् तर्कसङ्गतं नास्ति इत्यर्थः। कथम् अत्र विचारयति भगवान् भाष्यकारः। स्त्र्यन्तस्य प्रातिपदिकस्य उपसर्जनस्य ह्रस्वा भवति इत्युच्यते। तो गोस्त्रियोरुपसर्जनस्य इति सूत्रेण यत् स्त्री प्रत्ययान्तम् उपसर्जनं प्रातिपदिकं तस्य ह्रस्वा भवति। अत्र समासे तत्र यानि घटकानि पदानि या घटके पदे भवतः तत्र एकं प्रधानं भवति एकम् उपसर्जनं भवति इति धिया भाष्यकारः कथयति। प्रधानम् उपसर्जनम् इति च सम्बन्धशब्दौ हेतु, अर्थात संबंध शब्दों कथम भवतः यतो हि सापेक्षम प्रधानम उपसर्जनम भवति। एतन्निरूपित प्रधानत्वम एतन्निरूपित उपसर्जनत्वम, अतएव संबंध शब्दों यथा पुत्रस्य अभावे कश्चन पिता न भवितुमर्हति, एवं पितुर अभावे कश्चन पुत्रः न भवितुमर्हति, एवमेव यावत् प्रधानं नास्ति तावत् कश्चन तत्र उपसर्जनत्वेन अङ्गीकर्तुं शक्यते। एवं यावत् किञ्चित् उपसर्जनं नास्ति तन्निरूपित प्रधानत्वम् अपि न भवितुमर्हति। संबंध शब्दो एतो भवति। एवं तत्र विचारः अस्ति। फलतः तत्र संबन्धात् एतत् गन्तव्यं यं प्रति यत् अप्रधानं तस्य च चेत् सः अन्ता भवति। तात्पर्यं किमस्ति? तत्र संबंधात् एतत् गन्तव्यं यं प्रति यत् अप्रधानं। तो यम
प्रधान विशेषम प्रति या यम प्रधान रूपः यः संबंधी तम प्रति यत अप्रधानम तस्य अप्रधानस्य च चेत तस्य अप्रधानस्य चेत सह प्रधान रूपः संबंधी अंतः भवति एवं तत्र स्वीक्रियते। एवं च अवश्यमेव ज्ञातव्यम्। ये तो ही सर्वत्र प्रधानम पश्चात भवति अप्रधानम पूर्वम भवति। प्रधानम नाम विशेष्यम अप्रधानम नाम विशेषणम तदेव उपसर्जनम। उपसर्जनम आदौ तिष्ठति एवं प्रधानम पश्चात तिष्ठति। अतएव भाष्यकारः कथयति तत्र संबंधात् एतद् गन्तव्यं गन्तव्यो नाम अवगन्तव्यं बोध्यं ज्ञातव्यं। यम प्रति यत अप्रधानम यम प्रधान रूपः यः संबंधी तम प्रति यत अप्रधानम उपसर्जनम् इत्यर्थः। तस्य चेत सह प्रधान रूपः संबंधी अंतः भवति अर्थात वाक्यस्य अन्त्यावयवः भवति। अवश्यं च एतदेव विज्ञेयः अर्थात एवमेव स्वीकरणीय बोध्यं वा। उच्यमानेऽपि हि प्रतिषेधः ये प्रसज्येत पंचकुमार्यः प्रिया अस्य पंचकुमारी प्रियः दश कुमार्यः प्रियाः अस्य इति दश कुमारी प्रियः। तो अत्र दोषः सः एवं यदा स्वीक्रियते तदापि अत्र दोषः स्यात्। कथं पंचकुमार्यः दश कुमार्यः अत्र दिगु समासः। दिगु इत्यस्य तत्पुरुष संज्ञा वर्तते। संख्या पूर्वो दिगु दिगुश्च तत्र तत्पुरुषः भवति तत्पुरुष संज्ञा वर्तते। परवल तत्र तत्पुरुषे उत्तर पदार्थ प्रधानः तत्पुरुषः। अतः अत्र कुमारी शब्दः प्रधानत्वेन अंगीक्रियते। किन्तु यदा बहुव्रीहि समासः भवति तर्हि प्रिय शब्दः तत्र अन्ते तिष्ठति वाक्ये। उत्तरपदत्वेन न प्रिय शब्दः भवति। फलतः अत्र यत् प्रधानं वर्तते सः अन्तः नास्ति। यदा अन्तः नास्ति तो उच्यमानेऽपि हि इह प्रतिषेधः प्रसज्येत। अर्थात अत्र कुमारी शब्दे पूर्वपदं तत्र कुमारी अत्र पंचकुमारी शब्दः अत्र पूर्वपदं न भवति। त्रिपदे बहुव्रीहौ कृतयोः द्वयोः पदयोः द्विगु समासः। पंचकुमारी शब्दः यः भवति तत्र पूर्वपदं न भवति। पूर्वपदत्वाभावात् अत्र उपसर्जनत्वं कथं भवितुमर्हेत् इति प्रश्नः। यतो हि लौकिकार्थ सामानाधिकरण शास्त्रीयस्यैव अत्र ग्रहणं भवति। केवल लौकिकस्य ग्रहणे तु तत्र गार्गी चासो बृन्दारिका च इति गार्ग बृन्दारिक के अत्र बृन्दारिका शब्दस्य गुणशब्दत्वात् अप्रधानत्वात् उत्तरपदत्वात् तदन्तस्य समास प्रातिपदिकत्वाच्च ह्रस्वा प्राप्ति स्यात् इत्यर्थः। अतएव एवं रूपेण अत्र उक्तं वर्तते। अत्रोच्यते अतः अत्र प्रतिषेधः करणीयः तात्पर्यमित्थं वर्तते। कपि च प्रतिषेधो वक्तव्यः। अर्थात कप परे अपि ह्रस्वस्य ह्रस्वस्य प्रतिषेधः वक्तव्यः। भव्यः
कुमार्यः यस्य असौ बहुकुमारीकः अत्र शेषात् विभाषे इत्यनेन कप् प्रत्ययः बहुवृषलीकः बह्व्यः वृषल्यः अस्य असौ बहुवृषलीकः अत्रापि अत्र ह्रस्वः प्राप्नुयात् अत्र कपिच इति यत् वार्तिकं वर्तते तत्र कपि इति यत्र या सप्तमी सा तत्र परसप्तमी नास्ति न च सतसप्तमी अपितु विषय सप्तमी वर्तते अत्र कप विषये अर्थात कप प्रत्ययस्य कप प्रत्यय विधानस्य संभावना भवति सः कप प्रत्ययस्य विषयः जायते अत्र कप प्रत्यय विषये इत्यर्थः यतो हि अत्र ह्रस्वः कपः प्राक् भवति फलतः कप विषय अत्रैव तत्र कपिच इत्यत्र यत् कथितं यत् विषय सप्तमी वर्तते चेत् अत्र सति सप्तमी क्रियते तर्हि तत्र प्राप्तिरेव ह्रस्वस्य भवितुमर्हति तो प्राप्तौ सत्यामेव निषेधः यदा प्राप्तिरेव नास्ति तर्हि निषेधस्य कथनं किमर्थम् इति प्रश्नः अतएव कपि इत्यत्र कपिच इति वार्तिके विषय सप्तमी स्वीक्रियते एवमेव द्वन्द्वे च प्रतिषेधो वक्तव्यः कुक्कुट मयूर्यौ कुक्कुटश्च मयूरी च इति कुक्कुट मयूर्यौ अत्र द्वन्द्व समासः इतरेतर द्वन्द्व समासः इतरत्व उभय पदार्थ प्रधानो अत्र उभय पदार्थो प्रधानो भवतः अत्र समासार्थे अवयवार्थस्य अप्राधान्यात् अतएव अत्र यतो हि अत्र द्वन्द्व समासे तत्र अनेकमन्य पदार्थ इत्यस्मात् अनेकम् इत्यस्य अनुवृत्तिर्भवति अतएव चार्थे वर्तमानम् अनेकं सुबन्तं समस्यते इत्यस्य अर्थः यथा अन्य पदार्थे वर्तमानम् अनेकं सुबन्तं समस्यते अनेकमन्य पदार्थे सूत्रे तथैव अत्रापि चार्थे वर्तमानम् अनेकं सुबन्तं समस्यते इत्यत्र अतः अनेक इत्यस्य अनुवृत्त्या अत्र प्रथमादिष्टत्वात् अत्र मयूरी इत्यस्य शब्दस्य उपसर्जन संज्ञा भविष्यति अतः अत्र मयूरी इत्यस्य अत्र ह्रस्वः स्यात् इति प्रश्नः तस्य प्रतिषेधः वक्तव्यः द्वन्द्वे च प्रतिषेधः वक्तव्यः इति वार्तिक उपस्थापनस्य आशयः अत्र कैयटः प्रतिपादयति समासार्थे अवयवार्थस्य अप्राधान्यात् अनेकम् इत्यस्य अनुवृत्त्वा प्रथमादिष्टत्वाच्च मयूर शब्दस्य उपसर्जनत्वं मयूर शब्दस्य उपसर्जनत्वं भवति अत्र एतस्मिन् विषये नागेश किञ्चित् नागेशस्य कथनं भिन्नं वर्तते प्रथमानिर्दिष्टत्वात् मयूर शब्दस्य उपसर्जनत्वम् इति कैयट कथनेन प्रतीयते यत् प्रथमादिष्टं समास उपसर्जनम् इति सूत्रेण मयूरी शब्दस्य उपसर्जन संज्ञा भवति तस्मिन् विषये एव अत्र नागेश भट्टः प्रतिपादति परेतु एक विभक्ति चा पूर्व निपाते इति सूत्रेण उत्सर्जनत्वम् समासे समासापेक्षया तत्र च नियत विभक्ति तत्त्वम् समासे यन् नियत विभक्तिकं तदुपसर्जन संज्ञं स्यात् न तस्य पूर्व निपात इति सूत्रार्थः तत्र वर्तते तो समासे प्रथमान्दिष्टम् इति तत्र उल्लिखितं नास्ति एक विभक्ति चा पूर्व निपाते इति सूत्रे अथ च द्वन्द्वे प्रथमान्तमस्त्येव नहि
केवलम् एकं प्रथमान्तं नास्ति, सर्वेपि तत्र सर्वाणि पदानि या सर्वाणि प्रातिपदिकानि, प्रातिपदिकं तु नेतो हि सुबन्तानामेव समासः इति कृत्वा सर्वाणि पदानि प्रथमान्तानि एव भवन्ति। तो प्रथमान्तानाम् एव न परिनिष्ठित विभक्त्या, द्वन्द्वस्य प्रथमान्तानामेव भवति, तत्र न परिनिष्ठित विभक्ता भवति। कथं? वाक्ये प्रत्येकमेव कर्मत्वकरणत्वाद्यवगत्या समासे च समुदाय तदवगत्या समास समानार्थत्वाभावेन तस्य वाक्यत्वा संभवात्। यतोहि केवलं प्रथमान्तानामेव भवति एवं नास्ति। यथा राम लक्ष्मणौ गच्छतः इति रामस्य लक्ष्मणस्य इत्यत्र प्रथमान्तत्वम् आगयति। राम लक्ष्मणौ पश्य अत्र कर्मत्वं भवति। राम लक्ष्मणाभ्याम् एतत् कर्म निष्पाद्यते अत्र तृतीया भवति। राम लक्ष्मणाभ्यां ददातु अत्र संप्रदानं चतुर्थी भवति। तो एवं रूपेण द्वन्द्व विषये सर्वाः अपि विभक्तयः भवितुमर्हन्ति, केवलं प्रथमान्तं नास्ति। अतः प्रथमान्तम् इत्यस्य कथनस्य आवश्यकता नास्ति। अतएव कथयति नागेशभट्टः, वाक्ये प्रत्येकमेव कर्मत्वकरणत्वाद्यवगत्या समासे च समुदाय एव तदवगत्या समास समानार्थत्वाभावेन तस्य वाक्यत्वा संभवात्। तत्र समास समानार्थत्वं तत्र न भवति। अतएव यत्र प्रत्येकम् अवगतये तादृश प्रयोग भवति तत्र अत्र समस्त असमस्तं प्रयोगं तत्र कृते। यथा च वेदे यदग्नये च प्रजापतये च, अत्र प्रत्येकं प्रयोगः वर्तते। कुत्रापि समुदितं प्रयोगः भवति। यथा देवदत्त्वम् अग्निशोमौ, अत्र समासः समुदितस्य ग्रहणं वर्तते। एवं रीत्या अथ प्रथमान्निर्दिष्टत्वात् मयूर शब्दस्य उत्सर्जनत्वम् इत्यस्य किं तात्पर्यम्? नागेशभट्टमतेन तु एतत् शोभनं नास्ति। अत्र कथं भूतं समाधानम् अत्र अपेक्षते, अथवा एतदेव कथनीयम्। रभसा कैयटेन इत्थं प्रतिपादितं, वस्तुतः तत् एतत् समीचीनं नास्ति इत्यपि वक्तुं शक्यते। किन्तु अत्र समाधानं किञ्चित् अपेक्षत एव। किं समाधानमत्र करणीयम् इति तावत् विचारः भवति। अत्र एवं करणीयं भवति। यत् अत्र एवं भवति यत् सामान्य रूपेण समासः प्रथमान्तानां भवति। अतएव तद्दृष्ट्या प्रथमान्त विषये तथा उक्तं नागेशभट्टे। अतएव तादृशः प्रयोगः तेषां मते जातः वर्तते। चेत् इत्थं स्वीक्रियते तदा पूर्वं प्रथमान्तानां समासः, अनन्तरं वाक्ये विविध विभक्त्यन्तानां प्रयोगः। यथा राम लक्ष्मणौ पश्य, राम लक्ष्मणाभ्यां
क्रियते कार्यं क्रियते रामलक्ष्मणाभ्यां देहि इत्यादि तत्र विविधाः विभक्तयः तत्र भवन्ति इति वक्तुं शक्यते। किन्तु एवं नास्ति यत् केवलं तत्र सर्वत्र प्रथमान्तानां समासः न भवति। इत्थं विचार्यैव अत्र तादृशप्रयोगः कैयटेन विहितः। अनेन ज्ञायते अत्र पक्षद्वयं भवति। प्रथमः पक्षः तत्र एवं जायते यत् प्रथमान्तानामेव समासः। यदा प्रथमान्तानामेव समासः तदि प्रथमान्तत्वात् अन्त्यं पदं वर्तते, तो हि प्रबललिङ्गं द्वन्द्व तत्पुरुषयोः इति रीत्या प्रधानत्वं स्वीकृत्य परत्वस्य यद्यपि द्वन्द्वे तत्र उभय पदार्थ प्रधानः द्वन्द्व इति वर्तते, तथापि यत् कयाचित् रीत्या प्रथमान् दृष्टत्वात् तस्य स्वरूपं मत्वा तथा प्रयोगः भवति इति वक्तुं शक्यते। अग्रे तत्र विचारः भवति, भाष्यकारः समाधाति उक्तं वा किमुक्तं कपि तावत् उक्तं न कपि इति प्रतिषेधः। कप विषये यत् उक्तं यत्र कप विषये अत्र ह्रस्वः प्रसज्येत तस्य प्रतिषेधः करणीयः। भाष्यकारः कथयति न कपि इति यत् सूत्रः निषेधसूत्रं वर्तते। न कपि इति निषेधसूत्रं यद् वर्तते तन्निषेधसूत्रं कथयति कपि परे ह्रस्वः न भवति इति। एतत् सूत्रस्य आशयः। अत्र यदा न कपि इति सूत्रं कप परे ह्रस्वस्य निषेध विषये वर्तत एव, तर्हि पृथक्तया कप विषये ह्रस्व निषेधस्य आवश्यकता नास्ति इति वक्तुं शक्यते। एतस्मिन् विषये भाष्यकारः कथयति अयं विचारः शोभनः नास्ति। यतो हि न कपि इति सूत्रं भिन्न विषये वर्तते, तो भिन्न विषये प्राप्तः यः ह्रस्वः तस्य निषेधं विदधाति। अतः एतत् युक्तिसंगतं कथनं नास्ति इति धिया नैतत् अस्ति युक्तं नैतदस्ति उक्तम्। एतत् उक्तं नास्ति। केण इति या ह्रस्व प्राप्तिः तस्याः प्रतिषेधः, अर्थात् केण इति सूत्रेण यत्र कपरे ह्रस्वस्य प्राप्तिर्भवति तस्य न कपि इति सूत्रं निषेधं विदधाति। अतः गोस्त्रीरूपसर्जनस्य इति सूत्रेण प्राप्तः यः ह्रस्वः तस्य निषेधं विधातुं नार्हति इति प्रतिपादनस्य आशयः। उत एतत् कथम् अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा इति नियमः। यः प्रतिषेधः विधिः सः अनन्तरस्य विधोति। अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा इति सूत्रतात्पर्यं वर्तते। अत्र केण इति सूत्रं कुत्र वर्तते, गोस्त्रीरूपसर्जनस्य इति सूत्रं कुत्र वर्तते इति तावत् विचारणीयम्। तद् विचारद्वारा एव प्रतिपादनीयं भवति। तत्र किमस्ति, अत्र गोस्त्रीरूपसर्जनस्य इति सूत्रं तत्र प्रथमाध्याये द्वितीयपादे उक्तं वर्तते। केण इति सूत्रं सप्तमाध्यायस्य चतुर्थपादे वर्तते। केण इति सूत्रस्य अनन्तरमेव न कपि इति सूत्रं वर्तते।
तर्हि प्रतिषेधः न कपि इति सूत्रविहितः केणः इत्यस्य अव्यभितम् अनन्तरं वर्तते इति कृत्वा केणः इति सूत्रस्यैव निषेधं विधास्यति न कपि इति सूत्रम् गोश्रीसर्जस्य सूत्रेण प्राप्तः यः ह्रस्वः तस्य निषेधं विधातुं नार्हति अनन्तरस्य विधिर्वा भवति प्रतिषेधः इति न्यायात् इति फलतः अत्र प्रतिषेधः करणीय एव न कपि इति सूत्र निषेधः न भवितुम् अर्हति अतः अवश्यं च एतदेवं एतत् एवं विज्ञेयम् भाष्यकार इत्थं स्वीकरणीयमेव अर्थात् एतस्मिन् विषये न काचन शंकावकाशः वर्तते न कश्चन शंकायाः अवकाशः वर्तते कथम् उच्यते यो हि मन्यते या च यावती च ह्रस्वप्राप्तस्याः सर्वस्याः प्रतिषेधः इति इहापि तस्य प्रतिषेधः प्रसेत् प्रियं ग्रामणि ब्राह्मणं कुलम् अस्य प्रिय ग्रामणिकः अत्र किमस्ति प्रियं ग्रामणि अत्र वर्तते ग्रामं नयति इति यत् कुलं तत् ग्रामणि इति भवति कथम् अत्र ग्रामणी ग्रामणी अत्र ग्राम पूर्वक नी धातु वर्तते ग्रामणी इति भवति किन्तु तत्र ह्रस्वत्वात् ह्रस्वो नपुंसके प्रातिपदिके ह्रस्वः भवति तेन प्रियं ग्रामणि इति भवति अत्र ह्रस्वः केन भवति ह्रस्वो नपुंसके प्रातिपदिक स्थितिः ह्रस्वः भवति तो प्रियं ग्रामणि ब्राह्मण कुलम अस्य प्रिय ग्रामणिकः अत्रापि केण इति सूत्रे न कपि इति सूत्रेण ह्रस्वस्य प्रतिषेधः स्यात् अतः एवं न कथनीयम् अतएव उच्यते यो हि मन्यते या च यावती च ह्रस्वतस्याः सर्वस्याः प्रतिषेधः इहापि तर्हि प्रतिषेधः प्रसेजेत् प्रियं ग्रामणि ब्राह्मण कुलम अस्य प्राग प्रिय ग्रामणिकः प्रिय सेनानिकः अत्र तु ह्रस्वः भवति केण इति सूत्रेण तस्य ह्रस्वस्य अपि अत्र प्राप्तिः प्रसज्यते अत्र न कपि इति सूत्रेण नैव ह्रस्वोपस्य प्राप्तिः तत्र ह्रस्वः भवति सः ह्रस्वः अत्रापि प्रसज्येत् अत्र अतः एवं नास्ति भाष्यकारः कथयति इदं तर्हि उक्तम् अर्थात इत्थं समाधानं भवति कपि कृते अनन्यत्वात् ह्रस्वत्वं न भविष्यति अर्थात यदा कप समासान्त प्रत्ययस्य विचारः भवति तदा ह्रस्वः न भवति कथम् अनन्त्यात् अनन्त्यत्वात् अन्त्ये न भवति तत्र प्रश्नः भवति इदमी सम्प्रदार्यं कप क्रियतां ह्रस्वत्वमिति किमत्र कर्तव्यं परत्वात् कप अन्तरंगं ह्रस्वत्वम् अन्तरंगतरः कप किम् एतस्य वाक्यस्य तात्पर्यं विचार्यते अत्र समासान्त प्रत्यय विषये कश्चन नियमः भवति यतोहि यदा समासः भवति यथा समासान्त प्रत्यय विषये किंचित उदाहरण पुरस्सरम् अस्माभिः यत्र विचार्यते अत्र यथा अव्ययीभाव समास प्रकरणे एव तत्र एकं सूत्रं वर्तते समासान्त प्रत्यय विधायकं तत्सूत्रमस्ति अव्ययीभावे शरत् प्रभृतिभ्यः इदं सूत्रं शरदादिगण पठितेभ्यः शब्देभ्यः समासान्तं टच प्रत्ययं विदधाति तत्र प्रयोगः वर्तते उपशरदमिति शरदः समीपम् उपशरदम् अत्र
शरद ngस उप इति अलौकिक विग्रह वाक्य तत्र अव्ययम विभक्त समीप समृद्धि इति सूत्रेण अत्र समास भवति। समास संज्ञानन्तरमेव अव्ययभावे शरद प्रतिभ्या इति सूत्रेण तत्र टच प्रत्यय भवति। यतो हि सिद्धान्ते अनुबंध विनिर्मुक्तस्यैव उपस्थितिः भवति इति कृत्वा अत्र शरदंगस टच उप या आ उप इति व्यवस्था भवति। अत्र अथवा इत्थं वक्तुं शक्यते तस्याम् अवस्थायामेव अत्र पूर्व तत्र उपसर्जन संज्ञा पूर्व निपाते उपशरद अ उपशरद ngस आ इति भवति। अनन्तरं प्रातिपदिक संज्ञा यतो हि समस्तं स्वरूपं उपशरद अ इत्येव तिष्ठति यथा तस्मिन् समये प्रातिपदिकत्वात् सुलोक भवति। अतएव समासावयवः एव समासान्त प्रत्ययः जायते इति अयं नियमः। अनया रीत्या अत्र यथा कप भवति कप विषये तादृशः नियमः। अतएव कप क्रियतां ह्रस्वत्वं वा अतएव कप कृते अनन्त्यत्वात् ह्रस्वं न भविष्यति इति कथनं वर्तते। ह्रस्वः कथं भवति कथं च कप भवति इति तावत् इत्यस्मिन् विषये विचारः भवति। यतो हि तत्र समासान्ताः इत्यस्य अधिकारः वर्तते। तो समासस्य अन्तः अन्त्यावयवः तो समासान्त इति वचनात् कप एव समासस्य अन्तः भवति नस्तु स्त्री प्रत्ययान्तं समास प्रातिपदिकं न भवति। यथा अत्र प्रिय ग्रामणिकः इत्यत्र पश्यतु। प्रियं ग्रामणि ब्राह्मणकुलम् अस्य यदा अत्र समासः तत्र प्रियसु ग्रामणिषु इत्यस्मिन् विग्रहे बहुव्रीहि समासे कृते सति अनन्तरं शेषात् विभाषा इत्यनेन कप प्रत्ययः तेन प्रियसु ग्रामणिषु को इत्यवस्थायां प्रातिपदिक संज्ञायां जातायां सुबलिक च कृते सति प्रिय ग्रामणिको प्रिय सेनानिको इति स्वरूपं जायते। तो अत्र किमस्ति समासान्त स्वरूपं सर्वत्र फलतः ककार स्त्री प्रत्ययान्तं यत् स्वरूपं तत् समासान्तं न भवति। को एव समासान्तः भवति सर्वत्र। अत्र उच्यते यत् पूर्वं किं भवति कप क्रियतां ह्रस्वत्वं वा किमत्र कथं प्रत्वात् कप इति कथितम्। यतो हि ह्रस्वोऽपि सावकाशः कप प्रत्ययोऽपि सावकाशः अन्यत्र। तो अन्यत्र लब्धयोः एकस्मिन् युगपत् प्रवृत्तिः तुल्यबल विरोधः तुल्यबल विरोधे परकार्यं स्यात् इति कृत्वा अत्र परकार्यं कप भविष्यति। तदा उच्यते अंतरंगम ह्रस्वत्वम्। कथम अंतरंगता? यतो हि अत्र उत्सर्जन स्त्री प्रत्ययान्त प्रातिपदिक मात्रम अपेक्षते ह्रस्व विधायकेन सूत्रेण। कपतु संपूर्णं समस्तं शब्दं वाञ्छति। यदा अत्र बहुव्रीहि समासे नद्युत्तर पदमपेक्षते इति कप बहिरंगः अंतरंगश्च भवति ह्रस्वः अतः पूर्वं ह्रस्वः भवति अंतरंगत्वात् अनन्तरं कप भवति इति उच्यते। भाष्यकारः कथयति एवं नास्ति। अंतरंगतरः कप
कथम अत्र अंतरंगतरः भवति कप् कैयटः कथयति पराभ्युपगामापेक्षया प्रकर्ष प्रत्ययः यतोहि पर अभ्युपगमापेक्षया परस्य ज्ञानापेक्षया तत्र यदो हि अंतरंगम ह्रस्वः तदा तत्र कथम ह्रस्वः अंतरंग तथा उच्यते द्वयोः स्पर्धमानयोः एकस्य बहिरंगत्वे तदपेक्षया अन्यसंतरङ्गो इति प्रकर्षाभावः अतिशयिकः यः वर्तते कः तत्र कप् भवति स समासान्तः केवलं तत्र समस्तं शब्दमेव अपेक्षते अथ च यः ह्रस्वः स च उत्सर्जनीयस्य प्रत्यांतं प्रातिपदिकं तत्रापि तादृशं समस्तं शब्दमेव अपेक्षते इति कृत्वा तादृशस्य स्वरूपम् अतः कप् अन्तरङ्गतरः भवति फलतः अन्तरङ्गतरत्वात् तस्यैव पूर्वं विधानं भविष्यति अनन्तरं ह्रस्वस्य प्राप्तिः तस्मिन् समये उत्तरपदत्वाभावात् अत्र ह्रस्वत्वं न स्यात् इति कथनस्य आशयः भाष्यकारः अत्र पुनः अपि विचारयति न चायं कप् समासान्तिच्चित्यते अत्र समासान्तः कप् इति नोच्यते तर्हि कीदृशः कप् अत्र उक्तः वर्तते कपि च इति वार्तिके भाष्यकारः अत्र कथयति तादर्थात् चाच्छाब्द्यं बोधयति अर्थात् कवार्थम् अत्र कप् उच्यते येषां पदानां समासः न तेषाम् अन्यद्भवति कपं तावत् प्रतीक्षते अर्थात् येषां पदानां समासः येषां पदानां तत्र परस्परं समासः भवति तेषां न तावत् तेषाम् अन्यद् भवति अर्थात् तानि पदानि उद्देश्य या ते पदे उद्देश्य वा किमपि कार्यं तावत् न भवति यावत् कप् प्रत्ययस्य विधानं न जायते अतएव भाष्यकारः कथयति येषां पदानां समासः न तावत् तेषाम् अन्यद्भवति कपं तावत् प्रतीक्षते अतः ह्रस्वोऽपि न भविष्यति पूर्वं कप् स्यात् अनन्तरं ह्रस्वः अतः ह्रस्वः बहिरङ्गः भवति इति कथनस्य आशयः अयं नियमः प्रधानत्वेन सर्वत्र आश्रितः इति कथनस्य आशयः भाष्यकारः कथयति द्वन्द्वेऽपि उक्तं तो एवं रूपेण कप् प्रत्यय कप् परे तत्र ह्रस्वस्य प्रतिषेधः न कथनीयः इति यत् कथनं वर्तते तत्तावत् व्याहतम् अर्थात् तत्समाधानं सञ्जातम् पूर्वम् अत्र उक्तमासीत् द्वन्द्वविषये द्वन्द्वसमास विषये तत्र स्यात् द्वन्द्वे च प्रतिषेधो भवतः कुक्कुटमयूर्यौ इत्यतः तत्रोच्यते द्वन्द्वेऽपि उक्तम् अर्थात् द्वन्द्व विषयेऽपि कथितं वर्तते किमुक्तं वरवल्लिङ्गमिति वरवल्लिङ्गं द्वन्द्व तत्पुरुषे परवल्लिङ्गमिति शब्दशब्दार्थौ शब्दशब्दार्थौ इत्यस्य किं तात्पर्यम् अर्थात् शब्दः शब्दार्थस्य उभौ गृह्येते उभयमादाय एव परवल्लिङ्गं द्वन्द्व तत्पुरुषौ भवतः तत्र कीदृशस्य उत्तरभागस्य ग्रहणं भवति तत्र यः औपदेशिकः स्त्रीलिङ्गः शब्दः वो शब्दः उपसर्जनसंज्ञकः तस्यैव ह्रस्वः भवति यत्र आतिदेशिकं भवति तत्र औपदेशिकस्य ह्रस्वत्वम् आतिदेशिकस्य श्रवणं भवति औपदेशिकस्य ह्रस्वत्वं भवति आतिदेशिकस्य श्रवणं भवति अतः अत्रापि दोषः नास्ति एवं रीत्या अत्र यत् पूर्वकथनं वर्तते भगवतः कात्यायनस्य पूर्वपदस्य प्रतिषेधो वो समासनिवृत्त्यर्थम् अयं दोषः पूर्णतया परिहृतः अतः गोस्त्रोरुत्सर्जनस्य इति सूत्रविचारे ये दोषाः उत्थापिताः तेषां समेषामपि वारणं सञ्जातम् अधुना सूत्रं वर्तते लुक् तद्धित् लुक् किं तात्पर्यम् एतस्य सूत्रस्य तावदुच्यते
लुक् तद्धित लुक् इति यत् सूत्रं तत् सूत्रं कथयति अत्र तद्धित लिखिसिति स्त्री प्रत्ययस्य उपसर्जनस्य लुक् भवति। तो तद्धित लुकि सति स्त्री उपसर्जनस्य स्त्री प्रत्ययस्य उपसर्जनम् इति प्रत्ययम् उपसर्जन या उपसर्जन संज्ञकः या स्त्री प्रत्ययः तस्य लुक् भवति। एवं रूपेण यत् तत्र दत्तम् वर्तते पंच इंद्राणि देवता अस्य तो सास्य देवता इति सूत्रत्र अण् प्रत्ययः अत्र तद्धिति प्रत्यये परे तस्याः स्त्री प्रत्यय तस्य स्त्री प्रत्ययस्य ङीप् इत्यस्य लुक् भवति। तेन पंचेन्द्रः एवं रूपेण दशेन्द्रः एते शब्दाः सिद्ध्यन्ति। अत्र तद्धित लुकि अवन्त्यादीनां प्रतिषेधो वक्तव्यः इति सूत्रं वर्तते इति तत्र वार्तिकम्। एतस्य किं तात्पर्यं वर्तते अत्र अवन्ती शब्दः कुन्ती शब्दः कुरु शब्दः अत्र अवन्तेः अपत्यम स्त्री कुन्तेः अपत्यम स्त्री एवमेव अत्र कुरु शब्दः वर्तते। अत्र कुरु देशे उत्पन्ना स्त्री इत्यादि विषये अत्र यः अणादि प्रत्ययाः भवन्ति अवन्ति शब्दात् कुन्ति शब्दात् तो तत्र एकं सूत्रं वर्तते स्त्रियाम् अवन्ति कुरुभ्यश्च इति सूत्रेण तेषां लोपः जायते। लोपस्य अनन्तरम् अत्र पुनः इतो मनुष्य जाते इति सूत्रेण ङीष् प्रत्यये कृते सति अवन्ति कुन्ति इति भवति। कुरु इत्यत्र उङ् प्रत्ययः भवति तत्र कुरुः इति सिद्ध्यति। अत्र एतेषां लुक् तद्धित लुक् इति स्त्री प्रत्ययस्य अत्र लुक् भवति न वा भवति एतस्मिन् विषये प्रश्नः एतद् वर्तते। अत्र विषये तावत् अयं विचारः प्रवर्तते यत् अत्र पुनः अत्र स्त्री प्रत्ययस्य लुक् भवति वा न वा भवति किं भवति अत्र तथा विचार्यते। यतो हि स्त्री प्रत्ययस्य लुक् एव लुक् तद्धित लुकि भवति कथं लुक् न भवति अत्र यतो हि तद्धित लुक् तु जातं सूत्रस्य तथैव अर्थः तद्धित लुकि सति उपसर्जन स्त्री प्रत्ययस्य लुक् स्यात्। अत्र उपसर्जन स्त्री प्रत्ययः अत्र भवति कुवन्ति कुन्ति कुरु इत्यत्र ङी प्रत्ययः ऊङ् प्रत्ययः तस्य लुक् भवतु। एतस्मिन् विषये उच्यते तद्धित लुकि अवन्त्यादीनाम् अप्रतिषेधः अलुक् परत्वात् अर्थात् तद्धित लुकि अवन्त्यादीनाम् अप्रतिषेधः अवन्त्यादीनां विहितस्य स्त्री प्रत्ययस्य लुक् न भवति। कथं न भवति तस्य प्रतिषेधस्य अनावश्यकत्वात्। अतएव भाष्यकारः व्याख्याति तद्धित लुकि आवन्त्यादीनाम् अप्रतिषेधः। अप्रतिषेधः इत्यस्य किं तात्पर्यम् अनर्थकः प्रतिषेधः अप्रतिषेधः अर्थात् तादृशस्य प्रतिषेधस्य आवश्यकता एव नास्ति। कथं तत्र प्रश्नः भवति लुक् कस्मात् न भवति लुक् कथं न भवति उच्यते अलुक् परत्वात् यत्र स्त्री प्रत्ययान्तात् परस्य तद्धितस्य लुक् तत्र लुकाभाव्यते। अर्थात् यदा स्त्री प्रत्ययान्तात् परस्य तद्धितस्य लुक् भवति तदा लुक् तद्धित स्त्री प्रत्ययान्तस्य लुक् स्त्री प्रत्ययस्य लुक् भवति। अत्र तु कृते लुक् स्त्री प्रत्ययः कृतः। अत्र किमस्ति
पूर्वं लुक् भवति अनन्तरं स्त्री प्रत्ययः जातः, अतः अत्र प्रतिषेधस्य आवश्यकता एव। उच्यते लुक् इति नैषा परसप्तमी शक्या विज्ञातुम्, अर्थात लुक् सति तत्र स्त्री प्रत्ययस्य लोपः भवति इत्यत्र एवं रूपेण अत्र परसप्तमी न स्वीकरणीया। यतोहि लुक् किं रूपं वर्तते? अभाव रूपम्। अभावेन सह भावस्य पौर्वापर्यं न वक्तुं शक्यते इति कश्चन नियमः। तो नहि लुका पौर्वापर्यं का तर्हि अत्र कीदृशी सप्तमी वर्तते लुक् इत्यत्र? उच्यते सति सप्तमी। सत् सप्तमी चेत् प्राप्त, सत् सप्तमी अत्र न करणीया। तो सत् सप्तमी इत्यत्र से लुक् सति, अर्थात् लुक् तत्र अभावस्यापि सत्ता स्वीकृते, अभाव रूपा सत्ता। अतएव पदार्थाः भाव रूपः अभाव रूपः भवन्ति इति न्याय सिद्धान्ते उक्तं वर्तते। तो लुक् सति अत्र सति सप्तमी चेत् प्राप्नोति, अत्र समाधानं भवति। एवं तर्हि इदम् इह व्यपदेशं सत् आचार्यो न व्यपदेशति। कथयति एवं तर्हि इदम् इह व्यपदेशम्, अर्थात तत्र एवं रूपेण व्यवहारः करणीयः। सत् व्यपदेशं सत् यत् सत् आचार्यो न व्यपदेशति। व्यपदेशं सत् अर्थात यत् व्यपदेशं प्राधान्यत्वेन यस्य ग्रहणम् आवश्यकं भवति, आचार्यः न व्यपदेश तस्य व्यपदेशं विशिष्टम् उपदेशं न करोति। किम्? अत्र उपसर्जनस्य इत्यस्य अनुवृत्तिर्भवति, उपसर्जनस्यैव ग्रहणं भवति। न च अत्र उपसर्जनं यद् वर्तते तत्र जातिरूपम् उपसर्जनं नास्ति। न जातिरूपम् उपसर्जनं इत्यस्य किं तात्पर्यम्? अर्थात् उपसर्जनग्रहणेन स्त्री प्रत्ययस्य प्रत्यय तत्र विशेष्यते। अत्र अप्रधानम् उपसर्जनम् इह गृह्यते, न शास्त्रीयम् उपसर्जनम्। अप्रधानम् उपसर्जनम् शास्त्रीयम् उपसर्जनम् इत्यस्य किं तात्पर्यम्? अर्थात् यत्र प्रथमादिष्टं समास उपसर्जनम् इति सूत्रेण उपसर्जन संज्ञा भवति, अथवा एकभक्ति चापूर्व निपाते इति सूत्रेण यस्य उपसर्जन संज्ञा भवति तत् शास्त्रीयम् उपसर्जनम्। यच्च अप्रधानम् उपसृज्यते विशेषणी भवति, यत् तत् उपसर्जनम् एतादृशं यत् उपसर्जनम् अप्रधान रूपम् तस्य अत्र ग्रहणं शास्त्रीयस्य उपसर्जनस्य ग्रहणं नास्ति। अवन्ती इति यः शब्दः वर्तते, कुन्ती शब्दः वर्तते, अत्र तु जातौ तत्र ज्ञानं भवति। यतोहि अत्र अवन्तेः अपत्यं स्त्री, कुन्त्याः अपत्यं स्त्री इति विग्रहे अत्र तत्र स्त्रीत्व जाति युक्ता तादृशी स्थितिः अत्र प्राधान्येन अभिधीयते। फलतः अत्र शास्त्र तादृशं जाति रूपम् एतस्य रूपं वर्तते। एवं रूपेण अत्र व्याख्यातं वर्तते। इत्थं लुक् तद्धित लुक् इति सूत्रस्य व्याख्यानं सम्पन्नं भवति। अनेन आयाति यत्र तद्धित लुक् सति पुनः स्त्री प्रत्ययस्य विधानं भवति, तस्य लुक् न भवति, किन्तु स्त्री प्रत्ययान्तात् विहितः यः प्रत्ययः तद्धित प्रत्ययः तस्य लुक् चेत् भवति, तस्य इति स्त्री प्रत्ययान्तस्यापि लोकः भवति। एवं रूपेण अत्र विचारः यथा तत्र सूत्रेऽपि प्रतिपादितं वर्तते। यथा सविष्ठा सुजाता सर्विष्ठा इति उदाहरणं सिद्धान्तकौमुद्यां दत्तं। तो सर्विष्ठा इति शब्दात् सर्विष्ठा नक्षत्रे जातः इति विग्रहे या सर्विष्ठासु जातः इति विग्रहे अत्र यः जात अर्थे तत्र जातः सूत्रेण यः अण् प्रत्ययः विहितः तस्य सर्विष्ठा फल्गुन्यनुराधा स्वातिश्य पुनर्वसु हस्त विशाखा षाढा बहुला लुक् इति सूत्रेण तस्य अण् प्रत्ययस्य लोपः भवति। अनन्तरम् अत्र तद्धित लुकि अर्थात तस्य अण् प्रत्ययस्य लुकि सति यह उपसर्जन स्त्री प्रत्ययः
सर्विष्ठा घटकः टाप् प्रत्ययः तस्यापि लुक् तद्धित् लुक् इति सूत्रेण लुक् भवतेन सर्विष्ठः इति रूपं विस्पृज्यते। एवं एतस्य तात्पर्यं वर्तते। इद्गोण्याः इति सूत्रस्य किं तात्पर्यं, कश्चार्थः एतस्य एतावत् उच्यते। अत्र एतस्य सूत्रस्य तात्पर्यं भवति यत् गोण्याः इति स्यात् तद्धित् लुकि। गोणी शब्दात् विहितः यः तद्धित् प्रत्ययः तस्य लुकि सति गोणी शब्दात् इत् प्रत्ययः भवति। पंचभिर्गोणीभिः क्रीतः पटः पंचगोणी। अत्र पंचभिः गोणीभिः क्रीतः अत्र एतस्मिन् विषये तेन क्रीतम् इति सूत्रेण अत्र प्रत्ययः तस्य च लुक् भवति। लुक् सति अत्र पंचगोणः इति स्यात्, किन्तु इद्गोण्यः अत्र गोण शब्दात् तत्र इत् प्रत्यय कृते सति पंचगोणिः इति रूपं भवति। तेन क्रीतम् इति सूत्रेण अत्र ठक् प्रत्ययस्य विधानं भवति। अत्र ठक् प्रत्ययः एवमेव अत्रापि तथैव बोध्यं वर्तते। अत्र लुक् तद्धित् लुक् इति सूत्रेण अत्र प्राप्तः यः लुक् भवति अत्रापि। एवं वस्तुतः अत्र लुक् तद्धित् लुक् इति सूत्रेण प्राप्तस्य स्त्री प्रत्ययस्य लुक् भवति, तस्यैव स्थाने तस्य निषेधं विधाय अत्र स्त्री प्रत्यय स्थाने इत्त्वं भवति इति तात्पर्यम्। एवं नास्ति लुक् तद्धित् लुक् सति तत्र इत्त्वं भवति एवं नास्ति। अपितु लुक् तद्धित् लुक् इति सूत्रं प्रबाद्य इद्गोण्याः इति सूत्रेण स्त्री प्रत्ययस्य स्थाने इत्त्वं भवति इति तात्पर्यम्। अत्र विचारः प्रवर्तते कश्चन। अत्र एवं भवतु, यतोहि अत्र प्रकरणं भवति ह्रस्वस्य। गोस्तिरुत्सद् इति सूत्रं ह्रस्वं विदधाति। तर्हि इद्गोण्याः न इति सूत्रं स्यात्। अत्र अर्थात् अत्र गोण्याः तत्र ह्रस्वं न भवति, इत् भवति। एवं कथं न क्रियते। गोण्या न इत्येव सिद्धम्। गोण्या न इत्येव सूत्रं भवति। इत्यस्यापि तत्र आवश्यकता नास्ति। गोण्या न अर्थात् गोण्याः अत्र पंचभिः गोणैः क्रीतः अत्र अर्थात् अत्र गोण्याः विहितः यः स्त्री प्रत्ययः तस्य लुक् न भवति, अपितु तस्य ह्रस्वः भवति। अर्थात् एक व्यक्ति चापूर् निपाते इति सूत्रेण गोणी शब्दस्य उत्सर्जन संज्ञा स्यात्, अनन्तरं च गोस्त्रिउत्सर्जन ह्रस्वः स्यात्। फलतः अत्र इद्गोण्या अत्र गोण्या न इति सूत्रं करणीयम्। इत् पदस्य आवश्यकता नास्ति। अत्र कारूपसिद्धिः स्यात् अनया रीत्या। पंचगोणी दशगोणी इत्येव सिद्ध्यात्। कथं स्यात्? ह्रस्वता हि विधीयते। अत्र ह्रस्वत्वम् अत्र विधीयते। गोस्त्रिउत्सर्जिते ह्रस्वः स्यात्। अत्र इति वा वचने तावत् इद् इत्येव उच्येत न इति वा। अत्र किं करणीयम्? अर्थात् इद्गोण्याः इति सूत्रं भवेत्, नाम गोण्याः न इति वा सूत्रं भवेत्। यतोहि इद्गोण्याः इति तदापि पंचगोणिः दशगोणिः इति रूपं स्यात्। गोण्याना तदा ह्रस्वत्वे सति पंचगोणिः दशगोणिः स्यात्। तर्हि किम् अत्र करणीयं? को वा विशेषः? अत्रोच्यते मात्रार्थं वा कृतं भवेत्।
अथवा मात्रार्थम इदम वक्तव्यम। गोणी मात्रम इदम गोणी, गोणी मात्रम अत्र गोणी, अत्र मात्रच प्रत्यय, मात्रार्थम मात्रच प्रत्यार्थम अत्र कृतम वर्तते। माने तत्र अत्र गोणी मात्रम इदम गोणी, गोणी मात्रम इति गोणी, इति गोण्या इति सूत्रे एवं रूपेण अत्र मात्रच प्रत्ययस्य लुक् वर्तते इति तावत्। उच्यते गोण्या इत्त्वं प्रकरणात्, उच्यते अशिष्यं गोण्या इत्त्वं। किं कारणं? प्रकरणात्, प्रकृतं ह्रस्वं ह्रस्व इति वर्तते। अर्थात गोण्या इत्त्व विधानम उचितम नास्ति, यतोहि अत्र ह्रस्वस्य प्रकरणम, यदा ह्रस्वस्य प्रकरणम तदा ह्रस्वे सति स्वयमेव पंचगोणी दशगोणी इति रूपं स्यात्, अत्र इद विधानस्य आवश्यकता नास्ति। तदा उच्यते किंतु सूत्री शब्द सूची शब्द विषय स्थिति भवेत्, न तु सूच्या, अत्रापि इत्त्वं प्राप्नोति। तत्र किंतु तत्र इत्त्वम् इष्यते। उच्यते सूच्याद्यर्थम अथापि वा, सूच्याद्यर्थम इदवर्षा सूची इत्यादि विषये एतत् सूत्रं वर्तते। पंचसूची दशसूची, अर्थात इद गोण्या इति सूत्रे, इस सूत्रं यत् अत्र उक्तं वर्तते, उपदिष्टं वर्तते, तर्हि पंचसूची दशसूची इत्यस्य सिद्धये अत्र एतस्य आवश्यकता वर्तते। अतएव एतत् वार्तिकं श्लोकवार्तिकं भवति, गोण्यानेति वक्तव्यं ह्रस्वता हि विधीयते इति वा वचने तावत् मात्रार्थम् आकृतं भवेत्। गोण इत्यं प्रकरणं सूच्याद्यर्थमथापि वा, अत्र एवं रूपेण एतस्य व्याख्यानं जायते। अनन्तरं तत्र अग्रे पुनः विचारः एतस्मिन् विषये भविष्यति। समयस्य समीपत्वात् अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।